तं विरूपाक्षं विश्वरूपाय वै नमो नमः सर्वो वै रुद्रस्तस्मै रुद्राय नमोऽस्तु पुरुषो वै रुद्रः सन्महो नमो नमः विश्वम् भूतम् भुवनम् चित्रम् बहुधा जातम् जायमानम् च यत् सर्वोऽप्येष रुद्रस्तस्मै रुद्राय नमोऽस्तु तद्रुद्राय प्रचेतसे मेढष्टमाय भोजे मरिन्दमगुम् हृदे सर्वोऽप्येष रुद्रस्तस्मै रुद्राय नमोऽस्तु यस्य वैकम् गत्यग्निहोत्रहवणे भवति प्रत्येवास्याहुतयस्तिष्ठन्त्यथो प्रतिष्ठित्यै सहना भवतु सहनौ भुनक्तु सह वीर्यम् करवावहै तेजस्विनावधीतमस्तु मा विद्विषावहै ॐ शान्तिः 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 पृथिवी शान्ता अग्निना शान्ता सामे शान्ता सुजगुम् शमयतु अन्तरिक्षगुम् शान्तम् तद्वायुना शान्तम् तन्मे शान्तगुम् सुजगुम् शमयतु यो शान्ता सादित्येन शान्ता सामे शान्ता सुजगुम् शमयतु पृथिवी शान्तिरन्तरिक्षगुम् शान्तिर्द्यौ शान्तिर्दिशः शान्तिरवान्तरदिशा शान्तिरग्निः शान्तिर्वायुः शान्तिरादित्यः शान्तिश्चन्द्रमा शान्तिर्नक्षत्राणि शान्तिरापः शान्तिरोषधयः शान्तिर्वनस्पतयः शान्तिर्गौः शान्तिरजाश्वः शान्तिः पुरुषः शान्तिर्ब्रह्म शान्तिर्ब्राह्मणः शान्तिः शान्तिरेव शान्तिः शान्तिर्मे अस्तु